हरि ओम सन्नो देवी रविश्रय आपोराणि एतद्वै नारायण साष्टाक्षरपदं यो वै नारायण साष्टाक्षरपदमिच्छेते अनुब्रह्म सर्वमायुर्विद्ये विन्दते प्राजापत्यं रायस्पोषं गोपत्यं ततो मृतत्वमश्नुतिथि एवं वेदाम् इच्छुपनिषदे अधकर्माण्याचार्यस्थानमुख्यन्ताम् उदकेनैव पूर्वपक्षाः पुण्यायेषु कार्याणि यज्ञोपवीतानां प्रदक्षिणं तन्दृष्टा शत्रुहन्तारं महर्षीणां स्वभावहं बभुववृष्ट्वां वैदेही भर्तारं परिशस्वजे तासामारी सुगत स्वयमानमुखाम्बुजः पीताम्बर स्वर्गीं साक्षात् मन्मथमन्मदः वैकुण्ठोऽति परो लोके श्रियासार्धं जगत्पते आस्ते विष्णुचिञ्चात्मा भक्तैर्भागवतैः सखः कदा पुरस्य कृतांग कल्पकध्वजार विन्दाङ्कुशवज्रलाञ्छनं त्रिविक्रमत्वमस्य श्रीमदिकलाण्ड कोटि ब्रह्माण्ड नायकस्य श्रीभू नीला समेतस्य श्री वेदगिरिलक्ष्मी नृसिंहस्वामिनः नित्योत्सवो भवतु ऐश्वर्याणां प्रवृद्धनमस्तु यजमानस्य क्षेमस्थैर्य विजयवीर्य अभयाैरारोग्यैश्वर्यात् भूयात् महन्तो अनुगृह्णन्तु सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु। ఈ పోస్ట్ నచ్చితే లైక్ కొట్టండి లేదంటే కామెంట్ చేయండి బట్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి।